शुभाङ्गशान्तिदस्रष्टा शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीपतिः श्रीमतां वरः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदश श्रीशश श्रीनिवासः श्रीदश श्रीशश श्रीनिवासः श्रीदश श्रीशश श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः श्रीमाल्लोकत्रयाश्रयः श्रीदश श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदश श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः